ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಪರಮರಹಸ್ಯಮಯ ಮಂತ್ರವೊಂದನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಈಶ್ವರ ದೇವರು ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಗರುಡಾಷ್ಟೋತ್ತರ ಶತನಾಮ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಳ್ಳಲಾಗಿದೆ ಮತ್ತು ಈ ಸ್ತೋತ್ರ ಶ್ರೀದೇವಿ ಹಾಗೂ ಈಶ್ವರ ದೇವರ ಸಂವಾದದ ರೀತಿಯಲ್ಲಿದೆ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತಿನಿಂದ ಕೇಳಲಿಕ್ಕೆ ಶುರು ಮಾಡಿ ಸತತವಾಗಿ 48 ದಿನಗಳ ಕಾಲ ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಮನಸ್ಸಿನ ಅಸಮಾಧಾನಗಳು ನಾಶವಾಗಿ ಮನಸ್ಸಿಗೆ ನೆಮ್ಮದಿ ಸಿಗ್ತದೆ, ಜೀವನವು ಸಂತೋಷವಾಗಿ ಕಳೆಯುತ್ತದೆ. ದುಃಖದಲ್ಲಿ ಮುಳುಗಿದವರ ಜೀವನದಲ್ಲಿ ಕೂಡ ಸುಖದ ಆಗಮನವಾಗುತ್ತದೆ. ಯಾವ ಪ್ರಾರ್ಥನೆ ಮಾಡಿದರೂ ಅದು ಈಡೇರುತ್ತದೆ, ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ನಾಗದೋಷ ಹಾಗೂ ಕಾಳಸರ್ಪದೋಷ ನಾಶವಾಗುತ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ನಾವು ಶ್ರೀ ಗರುಡದೇವರ ಜನ್ಮದ ರಹಸ್ಯವನ್ನು ತಿಳ್ಕೊಳ್ಳುವ. ಗರುಡದೇವರ ತಾಯಿ ವಿನತಾ ಮಾತೆಗೆ ಅವರ ಪತಿಯಾದ ಕಶ್ಯಪ ಮಹರ್ಷಿಗಳು 2 ಸಂತಾನದ ವರದಾನವನ್ನು ಕೊಟ್ಟರು ಮತ್ತು ಆ ಸಂತಾನಗಳು 2 ಮೊಟ್ಟೆಯ ಒಳಗಡೆ ಬೆಳೆಯುತ್ತಿದ್ದವು. 500 ವರ್ಷಗಳು ಕಳೆದ್ರೂ ಆ ಮೊಟ್ಟೆಯಿಂದ ಸಂತಾನಗಳು ಹೊರಗಡೆ ಬರಲಿಲ್ಲ. ಆಗ ವಿನತಾ ಮಾತೆ ಒಂದು ಮೊಟ್ಟೆಯನ್ನು ತಮ್ಮ ಕೈಯಿಂದಲೇ ಹೊಡೆದು ಬಿಟ್ರು. ಆಗ ಹೊರಗಡೆ ಬಂದ ಸಂತಾನ ಅಂಗವಿಕಲವಾಗಿತ್ತು. ಹಾಗಾಗಿ ಆ ಸಂತಾನ ವಿನತಾ ಮಾತೆಗೆ ದಾಸಿಯಾಗುವ ಶಾಪ ಕೊಟ್ಟಿತು ಮತ್ತು 2ನೇ ಮೊಟ್ಟೆಯ ಸಂತಾನ ದಾಸತ್ವದಿಂದ ಮುಕ್ತಿ ಕೊಡುತ್ತದೆ ಎಂದು ಹೇಳಿ ಅಲ್ಲಿಂದ ಹೊರಟು ಹೋಯಿತು. ಇನ್ನೂ 500 ವರ್ಷಗಳು ಕಳೆದ ನಂತರ 2ನೇ ಮೊಟ್ಟೆಯಿಂದ ಸಂತಾನ ಹೊರಗಡೆ ಬಂತು. ಆ ಸಂತಾನವೇ ಗರುಡ ದೇವರು ಮತ್ತು ಗರುಡ ದೇವರೇ ವಿನತಾ ಮಾತೆಯನ್ನು ದಾಸತ್ವದಿಂದ ಮುಕ್ತಗೊಳಿಸಿದರು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇವರಲ್ಲಿ ಯಾರು ಶನಿದೇವರ ಸಹೋದರ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಯಮದೇವರು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಪದ್ಮಲತಾ. ಪದ್ಮಲತಾ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗರುಡ ದೇವರು ಮೊಟ್ಟೆಯಿಂದ ಎಷ್ಟು ವರ್ಷಗಳ ನಂತರ ಹೊರಬಂದರು? ಎ 500 ವರ್ಷಗಳ ನಂತರ, ಬಿ 1000 ವರ್ಷಗಳ ನಂತರ, ಸಿ 1100 ವರ್ಷಗಳ ನಂತರ, ಡಿ 800 ವರ್ಷಗಳ ನಂತರ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಗರುಡ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗರುಡ ದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಿಮಗೆ ನಿಮ್ಮ ಜೀವನದಲ್ಲಿ ಯಾವುದೇ ರೀತಿಯ ತೊಂದರೆ ಇದ್ರೂ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರ ಜ್ಯೋತಿಷ್ಯಾಲಯದ ಗುರು ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರನ್ನು ಸಂಪರ್ಕಿಸಿ. ಗುರುಗಳು ಸಾಯಿಬಾಬಾ ಗುರುಗಳ ಹಾಗೂ ಗುರು ರಾಘವೇಂದ್ರರ ಭಕ್ತರು. ಸ್ಕ್ರೀನ್ ಮೇಲೆ ಕಾಣಿಸುತ್ತಿರುವ ನಂಬರ್ ಮೂಲಕ ಗುರುಗಳನ್ನು ಸಂಪರ್ಕಿಸಬಹುದು. ಇದಂ ತು ದಿವ್ಯಂ ಪರಮಂ ರಹಸ್ಯಂ ಸದಾ ಸುಜಪ್ಯಂ ಪರಮಾತ್ಮಯೋಗಿಭಿಃ ಮನೋಹರಂ ಹರ್ಷಕರಂ ಸುಖಪ್ರದಂ ಫಲಪ್ರದಂ ಮೋಕ್ಷಫಲಪ್ರದಂ ಚ. ಓಂ ನಮೋ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಯ. ಇದಂ ತು ದಿವ್ಯಂ ಪರಮಂ ರಹಸ್ಯಂ ಸದಾ ಸುಜಪ್ಯಂ ಪರಮಾತ್ಮಯೋಗಿಭಿಃ ಮನೋಹರಂ ಹರ್ಷಕರಂ ಸುಖಪ್ರದಂ ಫಲಪ್ರದಂ ಮೋಕ್ಷಫಲಪ್ರದಂ ಚ. ಓಂ ನಮೋ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಯ. ಇದಂ ತು ದಿವ್ಯಂ ಪರಮಂ ರಹಸ್ಯಂ ಸದಾ ಸುಜಪ್ಯಂ ಪರಮಾತ್ಮಯೋಗಿಭಿಃ ಮನೋಹರಂ ಹರ್ಷಕರಂ ಸುಖಪ್ರದಂ ಫಲಪ್ರದಂ ಮೋಕ್ಷಫಲಪ್ರದಂ ಚ. ಓಂ ನಮೋ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಯ. ಇದಂ ತು ದಿವ್ಯಂ ಪರಮಂ ರಹಸ್ಯಂ ಸದಾ ಸುಜಪ್ಯಂ ಪರಮಾತ್ಮಯೋಗಿಭಿಃ ಮನೋಹರಂ ಹರ್ಷಕರಂ ಸುಖಪ್ರದಂ ಫಲಪ್ರದಂ ಮೋಕ್ಷಫಲಪ್ರದಂ ಚ. ಓಂ ನಮೋ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಯ. ಇದಂ ತು ದಿವ್ಯಂ ಪರಮಂ ರಹಸ್ಯಂ ಸದಾ ಸುಜಪ್ಯಂ ಪರಮಾತ್ಮಯೋಗಿಭಿಃ. मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय। इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः। मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च। ॐ नमो लक्ष्मीनारायणाय।